जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः। ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः। सनः पर्षदति दुर्गानि विश्वा नावेव सिन्धुन्दुरितात्यग्निः। सनः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन्दुरितात्यग्निः। तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम्। तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम्। दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः। दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा। अग्ने त्वं पारयानव्यो अस्मात् स्वस्तिभिरति दुर्गाणि विश्वा। पूषा पृथ्वी बहुला न उर्वी भवातोकायतनयाय शय्योः। पूश्च पृथ्वी बहुला न उर्वी भवातोकायतनयाय शय्योः। विश्वानि नो दुर्गः जातवेदः सिन्धुर्ननाव दुरितातिपर्षि। विश्वानि नो दुर्गः जातवेदः सिन्धुर्ननाव दुरितातिपर्षि। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यवितातनूनाम्। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम्। पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्स्थतस्तात्। पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सधस्तात्। सनः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः। सनः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः। प्रत्नोषि कमीड्यो अध्वरेषु सना च होता नव्यश्च सत्सि। प्रत्नोषि कमीड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि। स्वाञ्चाग्ने तनुवं पिप्रयस्व सभ्यञ्च सौभगमाय जस्व। स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमाय जस्व। गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्र विष्णुरनुसञ्चरेम। गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्र विष्णोरनुसञ्चरेम। नाकस्य पृष्ठमभि संवसानो वैष्णवीर्लोक इहमादयन्ताम्। नाकस्य पृष्ठमभिसंवसानो वैष्णवीर्लोक इहमादयन्ताम्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ
शान्तिः शान्तिः शान्तिः